श्रीमद् वाल्मीकिरामायणं सुन्दरकाण्डं षष्ठः सर्गः हनुमान् पुनर्लङ्कालङ्करणाभूतं रावणनिवासमेत्य तदन्तिकस्थप्रहस्तादिभवनेषु वैदेहीमन्विष्य रावणगृहं प्राविशत्। सनिकामं विमानेषु विचरन् कामरूपदृक् विचचारकपीर्लङ्कां लाघवेन समन्वितः आससाद च लक्ष्मीवान् राक्षसेन्द्र निवेशनं प्राकारेणार्कवर्णेन बास्वरेणाभिसंवृतं रक्षितं राक्षसैर्भीमैः सिंहैरिवत महद्वनं समीक्षमानो भवनं चकाशे कपि कुञ्जरः रूप्यकोपहितैश्चित्रैः तोरणैः हेमभूषणैः विचित्राभिश्च वक्ष्याभिर्द्वारैश्च रुचिरावृतं राजास्थितैर्महामात्रैः शूरैश्च विगदश्रमैः उपस्थितमसंहार्यैः हयैः स्यन्दनयायिभिः सिंहव्याघ्रतनुग्राणैर्दान्ताकाञ्चन राजतीः घोषवद्भिर्विचित्रैश्च सदा विचरितं रथैः बहुरत्नसमाकीर्णं पराध्यासनभूषितं महारभसमावापं महारथमहासनं दृश्यैश्च परमोदारैः तैस्तैश्च मृगपक्षिभिः विविधैर्बहुसाहस्रैः परिपूर्णं समन्ततः विनीतैरन्तपालैश्च रक्षोभिश्च सुरक्षितं मुख्याभिश्च वरस्त्रीभिः परिपूर्णं समन्ततः मुदितप्रमदारत्नं राक्षसेन्द्रनिवेशनं वराभरणसङ्घादैः समुद्रस्वननिस्वनं तद्राजगुणसम्पन्नं मुख्यैश्वरचन्दनैः महाजनसमाकीर्णं सिंहैरिव महद्वनं बेरीमृदङ्गाभिहृतं शङ्खघोषविनादितं नित्यार्चितं पर्वसुतं पूजितं राक्षसैः सदा समुद्रमिव गम्भीरं समुद्रसमनिस्वनं महात्मनो महद्वेश्म महारत्नपरिच्छदं महारत्नसमाकीर्णं ददर्श स महाकपिः विराजमानं वपुषा गजाश्वरतसङ्कुलं लङ्काभरणमित्येव सोमन्यत महाकपिः चचार हनुमांस्तत्र रावणस्य समीपतः गृहाद्गृहं राक्षसानाम् उद्यानानि च सर्वशः वीक्षमानोऽप्य सन्त्रस्तः प्रासादाशचारसः अवप्लुत्य महावेगः प्रहस्तस्य निवेशनं ततोऽन्यपुप्लुवे वेश्म महापार्श्वस्य वीर्यवान् अतमेघप्रतीकाशं कुम्भकर्णनिवेशनं विभीषणस्य च तथा पुप्लुवे स महाकपिः महोदरस्य च तथा विरूपाक्षस्य चैव हि विद्युज्जिह्वस्य भवनं विद्युन्माले तथैव च बहुदंश्रस्य च तथा पुप्लुवे च महाकपिः शुकस्य च महावेगः सारणस्य च धीमतः तथा चेन्द्रजितो वेश्म जगामधर्युतपः जम्बुमाले सुमालेश जगामहरिसत्तमः रश्मिकेतोश्च भवनं सूर्यशत्रोस्तथैव च वज्रकायस्य च तथा पुप्लुवे स महाकपिः धूम्राक्षस्त्यार्थं
यात संपादेर भवनं मारुतात्मजः विद्युत् रूपस्य भीमस्य घनस्य विघनस्य च शुकनाभस्य चक्रस्य शठस्य कपटस्य च ह्रस्वकर्णस्य दंष्ट्रस्य लोमशस्य च रक्षसः युद्धेन्मत्तस्य मत्तस्य ध्वजग्रीवस्य साधिनः विद्युज्जिह्वानां तथा हस्तिमुखस्य च करालस्य विशालस्य शोणिताक्षस्य चैव हि प्लवमानः क्रमेणैव हनुमान् मारुतात्मजः तेषु तेषु महार्हेषु भवनेषु महायशाः तेषां वृद्धिमतां वृद्धिं ददर्श स महाकपिः सर्वेषां समतिक्रम्य भवनानि समन्ततः आससादात लक्ष्मीवान् राक्षसेन्द्रनिवेशनं रावणस्योपशयिन्यो ददर्श हरिसत्तमः विचरन् हरिशार्दूलो राक्षसीर्विकृते क्षणाः शूलमुद्गर हस्ताश शक्तितोमरधारिणः ददर्श विविधान् गुल्मान् तस्य रक्षस्पते गृहे राक्षसांश महाकायान् नानाप्रहरणो नोद्यतान् रक्तान् श्वेतान् असितांश्चापि हरींश्चापि महाजवान् कुलीनान् रूपसम्पन्नान् गजन् परगजान् गजारुजान् शिक्षितान् गजशिक्षायाम् ऐरावत समान्युधि निहन्तॄन् परसैन्यानां गृहे तस्मिन् ददर्श सः शरतश्च यथा मेधा मेघान् स्रवतश्च यथा गिरीन् मेघस्तनितनिर्घोषान् दुर्दर्शान् समरे परैः सहस्रं च वाहिनीस्तत्र जाम्बूनद परिष्कृताः हेमजालैरविच्छिन्नान् अविच्छिन्नास् तरुणादित्यसन्निभाः ददर्श राक्षसेन्द्रस्य रावणस्य निवेशने शिबिका विविधाकारा सकपिर्मारुतात्मजः लता गृहाणि चित्राणि चित्रशालगृहाणि च क्रीडागृहाणि चान्यानि दारुपर्वतकानि च कामस्य गृहकं रम्यम् दिवागृहकमेव च ददर्श राक्षसेन्द्रस्य रावणस्य निवेशने समन्दरसमप्रख्यं मयूरस्थानसङ्कुलं ध्वजयष्टिभिराकीर्णं ददर्श भवनोत्तमम् अनन्तरत्ननिचयं निधिजालं समन्ततः धीरनिष्ठितकर्माङ्गं गृहं भूतपतेरिव अचिर्भिश्चापि रत्नानां तेजसा रावणस्य च विरराज च तद्वेश्म रश्मिवानिव रश्मिभिः जाम्बूनदमया एव शयनान्यासनानि च भाजनानि च शुभ्राणि ददर्श हरियूतपः मध्वासव कृतग्लेदं मणिभाजनसङ्कुलं मनोरममसंवादम् संवादं कुबेरभवनं यथा नूपुराणां च घोषेण काञ्चीनां निस्वनेन च मृदङ्गतलनीर्घोषैः घोषवद्भिर्विनादितं प्रासादसङ्घातयुतं स्त्रीरत्नशतसङ्कुलं सुव्यूढकक्ष्यं हनुमान् प्रविवेश महागृहम् इत्याशे श्रीमद् रामायणे वाल्मीकिये आदिकाव्ये सुन्दरकाण्डे षष्ठः सर्गः।